गौतमादिभ्यो ब्रह्मविद्या संप्रदायकर्तृभ्यो वंश ऋषिभ्यो महद्भ्यो नमो गुरुभ्यः। ओम नमः कणाद गौतमादिभ्यो तर्कविद्या संप्रदायकर्तृभ्यो वंश ऋषिभ्यो महद्भ्यो नमो गुरुभ्यः। सर्वेभ्यो नमो नमः। श्री सोमनाथ संस्कृत विश्वविद्यालय द्वारा समायोजित शास्त्र परिचय प्रकल्पः नामके परिकल्पे अद्य वयं दर्शनशास्त्रस्य परिचयं सम्पादयामः। प्रथमं दर्शनं नाम किम् इति जिज्ञासायाम् उच्यते। दृशिर्प्रेक्षणे इत्यस्मात् धातोः भावकरणयोः ल्युट् इति सूत्रेण अन आदेशे सति दर्शनशब्दः निष्पद्यते। प्रेक्षणम् इत्युक्ते सामान्यार्थः मुख्यार्थः दृष्टिः इति, किन्तु अत्र लक्ष्यार्थः ज्ञापनम् इत्यर्थः स्वीक्रियते। तेन दर्शनशब्दस्य कः अर्थः इति जिज्ञासा भवति। तर्हि उच्यते दृश्यते अनेन इति दर्शनम्। दृश्यते ज्ञायते अनेन किं वस्तुतत्वम् इति दर्शनम्। अर्थात् येन साधनेन यस्य कस्यापि पदार्थस्य वा विषयस्य यथार्थज्ञानं भवति तत् दर्शनम् इति। दर्शनशास्त्रस्य का आवश्यकता इति चेत् जगति प्राणिमात्रस्य आध्यात्मिक आधिदैविक आधिभौतिकेति त्रिविध दुःखानि अनुभूयन्ते। सर्वे प्राणिनः एतदर्थमेव यतमानाः दृश्यन्ते यत् एतानि दुःखानि यानि सन्ति तेषाम् आत्यन्तिकं निवृत्तिः भवतु, अथ च सर्वदा मह्यं सुखमेव भवतु, कदापि दुःखं मा भवतु इति इच्छा भवति। तर्हि कथं त्रिविध दुःखेभ्यः मनुष्यः वा प्राणी विमुक्तो भवितुमर्हति? तर्हि तदर्थम् अस्माभिः ऋषिभिः बहु प्रयत्नेन अत्यन्त सूक्ष्मविषयाणां गवेषणं कृत्वा दर्शनानि उत्पादितानि। परमात्मनः आत्मतत्त्वस्य मोक्षस्य ज्ञानार्थमेव एतानि दर्शनानि समुत्पन्नानि सन्ति। सर्वेषां बाह्यविषयकज्ञानार्थं वस्तुतः अनेकप्रकारकाः उपायाः अनेकप्रकारकाः विद्याः विद्यन्ते, किन्तु धर्मार्थकाममोक्षेति चतुर्विधपुरुषार्थेषु परमपुरुषार्थप्रकारकानि परमार्थप्राप्तिकारकानि कानि सन्ति साधनानि इति चेत् केवलं दर्शनानि एव सन्ति। तथा अनुभूतविषयाणाम् अस्माभिः व्यवहारे अपि कश्चित् आगत्य कथयति यत् नद्याः तीरे फलत्रयं वर्तते इति। तर्हि अस्माभिः तथैव तस्य वार्ता न अङ्गीक्रियते। कुतः? यतोहि तत्र किमपि प्रमाणं नास्ति। नद्याः तीरे फलत्रयं कथं स्यात्? तत्र अस्माभिः प्रतिक्षणमेव प्रश्नः प्रक्ष्यते यत् नद्याः तीरे फलत्रयं कथमस्ति, किं तत्र प्रमाणं, भवता कथमुच्यते इति। तर्हि प्रमाणं विना बाह्यविषयानि एव अस्माभिः नाङ्गीक्रियन्ते। तर्हि मोक्षप्राप्त्यै, मोक्षस्तु अस्माभिः साक्षात् द्रष्टुं न शक्यते। तादृशमोक्षे अस्माकं ज्ञानमित्युक्ते तत्र प्रमाणेन विना कदापि न भवति। तर्हि प्रमाणैः अनुभूतविषयान् परीक्ष्य अननुभूतविषयान् वस्तुतत्त्वस्य यथार्थज्ञानस्य परमात्मकानुभवं कारयति इदं दर्शनशास्त्रम्। एवं परमतत्त्वस्य साक्षात्कारे यत् साधनभूतं वर्तते तदेव दर्शनशास्त्रम्। इतोपि
प्रपञ्चं वयं पश्यामः तर्हि एतस्य मूलं कदा अस्ति, कदा आरभ्य एतस्य प्रपञ्चस्य आरम्भः जातः, कदा आरभ्य एतत् चक्रं चलति इति अस्माभिः न ज्ञायते। तस्य समाधानमपि अन्वेष्टुं यदि गच्छामः तर्हि अपि किमपि समाधानं वयं बाह्यतः व्यवहारप्रपञ्चात् ज्ञातुं वयं न शक्नुमः। किन्तु तादृशप्रश्नार्थकसंसारस्य समाधानमपि प्रदर्शकं शास्त्रं वर्तते अस्माकं दर्शनशास्त्रम्। तर्हि पुनः किं नाम शास्त्रं? दर्शनमित्यस्य तावत् व्युत्पत्तिः अस्माभिः ज्ञाता अस्ति। तर्हि किं नाम शास्त्रम् इति चेत् शंसनात् शास्त्रं शिष्यते अनेन इति शास्त्रं। शिष्यते, उपदिश्यते। किम् उपदिश्यते इत्युक्ते शुभाशुभकर्माणि उपदिश्यते, सत्यासत्यज्ञानम् उपदिश्यते, भ्रमप्रमाज्ञानम् उपदिश्यते। एतत् कर्म साधु, एतत् कर्म असाधु, एतत् कर्म करणे भवतां लाभः, एतत् कर्म करणे भवतां दोषः इति धर्माधर्म यथार्थायथार्थज्ञानम् अस्मभ्यः दर्शनं शास्त्रम् उपदिशति। तस्मात् तानि सर्वाणि लक्षणानि यस्मिन् भवन्ति तदेव शास्त्रम्। तादृशलक्षण बहुयुक्तमेव अस्माकं दर्शनशास्त्रम्। तस्मात् दर्शनशास्त्रस्य शास्त्रत्वं तावत् सिद्ध्यत्येव। तर्हि पुनः एकः प्रश्नः भवति, एतानि दर्शनानि कदा आरभ्य सन्ति? एतेषां मूलं कुतः लभ्यते? आधुनिककालादेव एतानि दर्शनानि आगतानि, उत प्राचीनकालात् कदा आरभ्य इति चेत् दर्शनानां मूलस्थानं वेदः एव वर्तते। ब्राह्मणेषु, आरण्यकेषु, उपनिषत्सु एतेषां दर्शनानां, भारतीयदर्शनानां मूलस्रोतांसि अस्माभिः द्रष्टुं शक्यन्ते। उपनिषदः याः सन्ति ताः दर्शनानां परमं मूलस्थानमिति वक्तुं शक्यते अस्माभिः। तर्हि पुनः प्रश्नः भवति, संस्कृतवाङ्मये दर्शनानां स्थानं कीदृशमिति? कीदृशमित्युक्ते तत् वचसा वक्तुं न शक्यते, यतोहि दर्शनं विना अस्माभिः किमपि कर्म कर्तुं न शक्यते। यथा बाह्यप्रपञ्चे द्रष्टुं यदि नेत्रे न स्तः तर्हि कश्चन जनः कश्चिदपि विषयं सम्यक्तया ज्ञातुं न शक्नोति। तर्हि व्यवहारे एव नेत्रेभ्यः दृश्यमानविषयाणां यदि दर्शनं न भवति तर्हि जीवनम् अत्यन्तम् अधोगतियुक्तं भवति। तर्हि यदि यदर्थम् अस्माकं जन्म आगतमस्ति तस्मिन् विषये अस्माकं दर्शनं नास्ति, आध्यात्मिकं दर्शनं नास्ति, पारमार्थिकं दर्शनं नास्ति, तत्त्वज्ञानदर्शनं नास्ति, मोक्षशास्त्रस्य ज्ञानं नास्ति, तद् यदि वयं द्रष्टुं न शक्नुमः तर्हि किं वा कथनीयमत्र? सर्वेन्द्रियाणां नयनं प्रधानं व्यवहारे, तथैव सर्वेषु शास्त्रेषु दर्शनं मुख्यं मूलभूतं प्रधानमिति संस्कृतवाङ्मये अपि सर्वोच्चतमं स्थानं दर्शनानां दत्तमस्ति। कस्मात् इत्युक्ते एकमेव तत्र समाधानं वक्तुं शक्नुमः, तत्त्वज्ञाननिरूपणात्। मानवजन्मनः यदर्थं मानवजन्म अभवत् तस्य दर्शकमेव, सन्मार्गदर्शकमेव इदं दर्शनशास्त्रं। तदर्थं पुनः तत्र दर्शनस्य कानि पर्यायपदानि? दर्शनशास्त्रं केवलं दर्शनशब्दनाम्नैव कथ्यते वा इति चेत् न। दर्शनशास्त्रं तत्त्वशास्त्रं, ज्ञानशास्त्रम् इत्यपि एवं आन्वीक्षीशास्त्रम् इत्यादीनि अपि नामानि दर्शनशब्दस्य श्रूयन्ते। संस्कृतवेदेषु दर्शनशास्त्रस्य कानि स्रोतांसि प्राप्यन्ते
इति प्रश्ने सति तत्र दर्शनस्य उद्बीज अस्माभिः ज्ञातमेव वेदाः एव मुख्यस्थानानि वर्तन्ते इति। तत्र उदाहरणं ऋग्वेदस्य अस्य वामीयसूक्ते एकः मन्त्रः प्राप्यते, यथा को ददर्श प्रथमं जायमानम् अस्थन्वन्तं यदनस्थ बिभर्ति भूम्या असुरसृगात्मा क्व स्वित् को उपगात् प्रष्टुमेतत् इति। अस्मिन् मन्त्रे जगत्कारणस्य परमात्मनः तत्त्वविवेचना उपलभ्यते। एवमेव बृहदारण्यकोपनिषदि अपि आत्मविषयिण्याः चर्चायाः एकः मन्त्रः अस्ति, यथा आत्मा वारे द्रष्टव्यः श्रोतव्यो मन्तव्यो निदिध्यासितव्यः मैत्रेयी आत्मनि खलु अरे मते विज्ञाते इदं सर्वं विदितम् इति। तस्मात् उपनिषदः वैदिकवाङ्मये दर्शनानां सर्व उच्चतमं स्थानं वर्तते इति अनेन अस्माकं ज्ञायते। दर्शनशास्त्रे केषां विषयाणां चर्चा विहिता अस्ति इत्यपि प्रश्नः स्यात्। तत्र ब्रह्म किमस्ति, ब्रह्मणः स्वरूपं किमस्ति, ईश्वरः कः अस्ति, ब्रह्मप्राप्त्युपायाः के सन्ति, एवं इदं जगत् किम् अस्ति, अस्मिन् संसारे नित्यं किम् अनित्यं किमस्ति, इयं सृष्टिः कुतः उत्पन्ना, जीवः कः अस्ति, जीवात्मनः स्वरूपं किम्, मरणानन्तरं जीवस्य किं भवति, जीवस्य लक्षणं किम्, मोक्षप्राप्तेः उपायाः के इत्यादयः बहवः विषयाः, आत्मनः चिन्तनं, चेतनं किमस्ति, मनः आत्मा अस्ति वा, शरीरम् आत्मा अस्ति वा, इन्द्रियाणि आत्मा अस्ति वा इति इत्यादयः अनेकाः विषयाः यत् मानवजीवनस्य मानवजन्मनः उत्पत्तेः मूलकारणं तच्छेदकानि विषयानि बहूनि दर्शनशास्त्रेषु चर्चितानि सन्ति। पुनः प्रश्नः भवति, दर्शनशास्त्रस्य अध्ययनेन कः लाभः? अधुना विषयाः के चर्चिताः अस्माभिः ज्ञाताः, कः लाभः एतस्य दर्शनशास्त्राध्ययनेन इति चेत्, दर्शनशास्त्रं विशिष्टप्रकारकं विज्ञानं वर्तते। अतः अस्य अध्ययनेन द्विविधः लाभः भवति। एकः लाभः लौकिकः लाभः, द्वितीयः लाभः पारमार्थिकः लाभः। कः पारमार्थिकः लाभः इति चेत्, दर्शनशास्त्रे अध्ययनेन मोक्षज्ञानं साक्षात् भवितुं भवति। तथा परोपकारिता, भक्तिः, श्रद्धा, समर्पणम् इत्यादि सात्विकगुणानाम् अभिवृद्धिः भवति। अहंता, ममता इत्यादि भावानां परित्यागकारणात् मनुष्यः सर्वत्र समवस्थाम् अनुभवति। अतः मनुष्यः आध्यात्मिकम् आनन्दं प्राप्नोति। दर्शनशास्त्रस्य अध्ययनमात्रेणैव नान्येन। एवं दर्शनशास्त्रस्य अध्ययन एतावन्तः पारमार्थिकलाभाः सन्ति। तर्हि प्रश्नः भवति, लौकिकलाभः कः इति चेत्, कस्यापि पदार्थस्य ज्ञानं प्रमाणादेव भवति। अस्माभिः एतदपि चिन्तितं। तर्हि प्रमाणं विना न कश्चन वस्तु विषयं वा अस्माभिः अङ्गीक्रियते। तर्हि तादृशप्रमाणैः वस्तुपरीक्षणं कथम् इति ज्ञानं लौकिकलाभः इति ज्ञानं दर्शनशास्त्रात् भवति। अयमेकः लौकिकलाभः। एवं दर्शनशास्त्रे निरूपितानां जीवनमूल्यानाम् आचरणेन वयं स्वजीवनम् आनन्दमयं कर्तुं शक्नुमः। लौकिकविषयैः ये दुःखाः अस्माभिः अनुभूयन्ते, आधुनिककाले पश्यामः तर्हि
परीक्षायां यदि अनुत्तीर्णः भवति तर्हि सः जीवनस्य त्यागं करोति। यदि तस्य दर्शन सः दर्शनं पठति, दर्शनज्ञानं सः जानीयात्, तर्हि तादृशस्थितिषु यदा दुःखम् अत्यन्तं दुःखम् आगच्छेत् तदा जीवनस्य त्यागः करणीयः इति यदा सः चिन्तयति तस्मिन् समये तादृशचिन्तनं नैव करणीयं। वस्तुतः सः अस्माकं जीवने एकः भागः वर्तते। अनुत्तीर्णता अस्माकं जीवनलक्ष्यं नास्ति, सः एकः भागः वर्तते। अस्मिन् वर्षे अनुत्तीर्णाः भवामः, किन्तु आगामि वर्षे अनुत्तीर्णाः किमर्थं भवामः, इतोपि अहं परिश्रमं करोमि, सम्यक्तया उत्तीर्णतां प्राप्नोमि, कक्ष्यायां प्रथमं स्थानम् अहम् आगच्छेयम् इति अन्तःशक्तिं प्रदास्यति इदं दर्शनं। पारमार्थिक तादृशव्यवहारस्थले अपि तादृशज्ञानं केवलदर्शनशास्त्रेणैव भवति। तर्हि एकवारं तत् चिन्तनम् अस्मत्सु आगच्छेत् तर्हि तत् विहाय अनन्तरम् अस्माकं जीवनं सम्यक्तया वयं चालयितुं प्रभवामः। इतोपि दर्शनशास्त्राध्ययने बुद्धिः अत्यन्तं तीक्ष्णा भवति। सूक्ष्मविषयान् अत्यन्त अल्पविषयान् स्वीकृत्य इतस्ततः मनसः चाञ्चल्यं न भवति, स्थिरत्वम् आगच्छति। विषयं सम्यक्तया विचिन्त्य सत् किमस्ति असत् किमस्ति इति विचार्य तत्र मनुष्यः प्रवर्तते। कस्यापि विषयस्य सूक्ष्मातिसूक्ष्मरूपेण सः मनुष्यः विचारं कर्तुं शक्नोति। एतावन्तः लाभाः दर्शनशास्त्र अध्ययनेन सन्ति। वस्तुतः मनः वर्तते अपञ्चीकृतपञ्चभूतेभ्यः उत्पन्नः। तस्य स्वरूपं वर्तते चञ्चलत्वं। सर्वदा मनः चञ्चलत्वमेव प्रदर्शयति। तर्हि चञ्चलं यदा मनः भवति तस्य निरोधः कर्तुम् अत्यन्तं कठिनं भवति। तद् अभ्यासवैराग्यादिभिः अस्माभिः कर्तुं शक्यते, किन्तु तत् कथं तस्य मनसः चञ्चलसहितस्य मनसः निरोधः करणीयमिति अस्माकं दर्शनशास्त्राणि निर्दिशन्ति। तर्हि एतावान् लाभः वर्तते, तर्हि निश्चयेनैव दर्शनशास्त्राणि अस्माभिः अध्येतव्यानि। तानि दर्शनानि कति प्रकारकाणि इति चेत् वस्तुतः दर्शनशास्त्राणि द्विप्रकारकाणि सन्ति। आस्तिकदर्शनानि, नास्तिकदर्शनानि चेति। एतेषामेव वैदिकदर्शनानि, अवैदिकदर्शनानि इत्यपि नामान्तरं वर्तते। प्रथमम् आस्तिकदर्शनानि, नास्तिकदर्शनानि। एतयोः पदयोः कः अर्थः? कथम् आस्तिकदर्शनानि नास्तिकदर्शनानि इति आगतम् इत्यस्मिन् विषये किञ्चित् चर्चां कुर्मः। तत्र आस्तिकदर्शनानि इति किमर्थमुच्यते इति चेत् तत्र प्रकल्पद्वयं वर्तते। ईश्वरः अस्तीति ये अङ्गीकुर्वन्ति ते आस्तिकाः इति सामान्यतया वक्तुं शक्नुमः। अनन्तरं नास्तिकाः इत्युक्ते ईश्वरं ये नाङ्गीकुर्वन्ति ते नास्तिकाः इति वक्तुमपि शक्यते। एवं व्युत्पत्तिकथनद्वारा आस्तिकत्वं नास्तिकत्वम् आगतं वा इति चेत् एवं नागतं। वस्तुतः अस्ति ईश्वरः इति येषां मतिः ते आस्तिकाः इति कथयामः तर्हि अस्माकम् एकः दोषः आगच्छति। कुत्र? सांख्यदर्शने तथा मीमांसादर्शने। तत्र सांख्यदर्शने ईश्वरस्य कापि चर्चा नास्ति। तस्मात् चर्चा नास्ति इत्युक्ते तत्र अङ्गीकारः नास्ति इत्येव परोक्षतया अस्माभिः ज्ञायते। तथा तर्हि ईश्वरे येषां मतिः इति स्वीकारे सति सांख्यदर्शनस्य आस्तिकत्वं न स्यात्। तथा मीमांसादर्शने अपि ईश्वरस्य अङ्गीकारः नैव कृतः इति मीमांसादर्शनस्य पूर्वमीमांसादर्शनस्यापि आस्तिकत्वं न स्यात्। एवं तर्हि अन्यः एकः कुर्मः।
परलोके येषां मतिः ते आस्तिकाः, परलोके येषां मतिः नास्ति ते नास्तिकाः इति यदि लक्षणं कुर्मः तर्हि पुनः एकः दोषः। किं परलोकः वर्तते इति बौद्धाः अपि स्वीकुर्वन्ति तथा जैनाः अपि स्वीकुर्वन्ति। तर्हि परलोकम् अस्ति इति एतयोः अपि स्वीकारात् एतयोः अपि आस्तिकत्वम् आयाति। एवं परलोकं नास्ति इति के स्वीकुर्वन्ति इति चेत् केवल चार्वाकाः एव स्वीकुर्वन्ति। तर्हि केवल चार्वाकाः एव नास्तिकाः इति वक्तव्यं स्यात्। किन्तु वस्तुतः अत्र आस्तिकदर्शनानि 6 सन्ति, नास्तिकदर्शनानि 3 सन्ति। के ते इति चेत् आस्तिकदर्शनानि न्याय वैशेषिक सांख्य योग पूर्वमीमांसा उत्तरमीमांसा च। तथैव नास्तिकदर्शनानि अपि 3 सन्ति, चार्वाकदर्शनं, बौद्धदर्शनं, जैनदर्शनं च। तर्हि अधुना आस्तिकनास्तिकयोः कृतपरिभाषेषु यत् परलोकः अस्ति इति स्वीकुर्वन्ति ते आस्तिकाः इति कथने नास्तिकानाम् आस्तिकत्वापत्तिः, एवमेव ईश्वरः अस्ति इति ये अङ्गीकुर्वन्ति ते आस्तिकाः इति कथने सति सांख्यानां तथा पूर्वमीमांसकानां च नास्तिकत्वापत्तिः भवति स्म। तस्मात् किमुक्तम्, यथा निर्दिष्ट दर्शनानाम् आस्तिकत्वापत्तिः स्यात्, यथा निर्दिष्ट नास्तिकानां नास्तिकत्वापत्तिः स्यात्, नास्तिकत्वम् आयात, तदर्थम् एकः अस्माभिः नूतनः परिभाषा कृता अस्ति पूर्वजैः एव। तत् किमस्ति, वेदं प्रमाणत्वेन ये अङ्गीकुर्वन्ति ते आस्तिकाः, तथा नास्तिको वेदनिन्दकः इति मनुस्मृति। एतदनुसारं यदि वयं स्वीकुर्मः तर्हि वेदं प्रमाणत्वेन ये स्वीकुर्वन्ति, नैयायिकाः स्वीकुर्वन्ति, वैशेषिकाः अपि स्वीकुर्वन्ति, सांख्याः स्वीकुर्वन्ति, ते ईश्वरः अस्ति इति ते न स्वीकुर्युः, किन्तु वेदस्तु प्रामाण्यत्वेन तैः स्वीक्रियते। तदर्थं तेपि आस्तिकाः एव भवन्ति। तथा मीमांसकाः, पूर्वमीमांसकाः अपि वेद एव तेषाम् ईश्वरः, वेदः एव, वेदमन्त्राः एव ईश्वरः इति वेदस्य प्रामाण्यस्वीकारात् पूर्वमीमांसादर्शनस्यापि नास्तिकत्वं भवत्येव। तथा नास्तिको वेदनिन्दकः, यः वेदं प्रमाणत्वेन नाङ्गीकरोति, यथा चार्वाकः, सः वेदं प्रमाणत्वेन नाङ्गीकरोति। एवमेव जैनाः बौद्धाः अपि वेदं प्रमाणत्वेन न स्वीकुर्वन्ति इति कारणात् तेषां नास्तिकत्वं भवति। तथा च नास्तिकत्वं कथमागतम्, आस्तिकत्वं कथमागतम् इति अस्माभिः ज्ञातम्। पुनः तत्र जिज्ञासा भवति, अधुना कानि नास्तिकदर्शनानि? अल्पाच्च तरः इति पाणिनीयसूत्रानुसारम् आस्तिकदर्शनानि 6 सन्ति, नास्तिकदर्शनानि 3 सन्ति इति कारणात् त्रयस्यैव वयं प्रथमं स्वीकुर्मः। नास्तिकदर्शनानि चार्वाक, बौद्ध, जैनदर्शनानि सन्ति। चार्वाकदर्शनस्य कः प्रवर्तकः इत्युक्ते बृहस्पतिः। बृहस्पतिः चार्वाकदर्शनस्य प्रवर्तकः। एवमेव बौद्धदर्शनस्य भगवान् बुद्धः प्रवर्तकः वर्तते। एवं जैनदर्शनस्य भगवान् महावीरः प्रवर्तकः वर्तते। अनन्तरं कानि आस्तिकदर्शनानि, तेषां प्रवर्तकाः के, तेषां भाष्यकाराः के इति चेत् तत्र न्यायदर्शनं, वैशेषिकदर्शनं, सांख्यदर्शनं, योगदर्शनं, पूर्वमीमांसादर्शनं, उत्तरमीमांसादर्शनं चेति 6 दर्शनानि आस्तिकदर्शनानि इति उच्यन्ते। तत्र न्यायदर्शनस्य प्रवर्तकः वर्तते महर्षिः गौतमः। अत्र षण्णां दर्शनानां युगलत्रयं वर्तते। युगलत्रयम् इत्युक्ते 6 दर्शनानि वस्तुतः सन्ति, किन्तु एतेषां युगलत्रयत्वेनापि स्वीक्रियते।
युगलत्रयं कथं स्वीक्रियते इति चेत् द्वयोः दर्शनयोः एकत्रीकरणद्वारा युगलत्रयम् अस्माभिः स्वीक्रियते। तत्र योगः कथं क्रियते इति चेत् तेषु दर्शनेषु शास्त्रेषु ये समानविषयाः सन्ति, साम्यं ययोः दर्शनयोः वर्तते तयोः दर्शनयोः एकं युगलं कृतं वर्तते। तथा करणद्वारा एव न्यायवैशेषिकौ एकयुगलं, साङ्ख्ययोगौ अन्यद्युगलं, पूर्वमीमांसा उत्तरमीमांसा इति अन्यत् युगलम् आहत्य युगलत्रयम्। तत्र न्यायवैशेषिकयोः किं साम्यं वर्तते इति चेत् तत्र प्रतिपादनशैली यथा वैशेषिकदर्शने पदार्थानां निरूपणं कृतं वर्तते, तथैव न्यायदर्शने प्रमाणानां निरूपणं कृतं वर्तते। तस्य प्रतिपादनशैली द्वयोः दर्शनयोः साम्यं वर्तते इत्यस्मात् कारणात् एते दर्शने समानतन्त्रयुक्ते न्यायवैशेषिकदर्शनमिति स्वीक्रियते। वस्तुतः वैशेषिकदर्शनमेव न्यायदर्शनादपि प्राचीनं वर्तते, किन्तु पुनः अल्पाचतरः इति पाणिनीयसूत्रन्यायेन प्रथमं न्यायदर्शनस्य नाम स्वीक्रियते, अनन्तरं वैशेषिकदर्शनस्य नाम स्वीक्रियते। एवं साङ्ख्ययोगदर्शनयोः अपि समानतन्त्रत्वं स्वीक्रियते। कस्मादित्युक्ते तत्र साङ्ख्यदर्शने प्रकृतिपुरुषयोः कारणं, सृष्टेः कारणं कथम् आगतमिति व्यावहारिकं ज्ञानं सर्वं तत्र प्रतिपादितं वर्तते। ततः इतोपि किञ्चित् अग्रे गत्वा यौगिकैः साधनद्वारा कथम् आध्यात्मिकं ज्ञानं उन्नतिं कुर्यात् इत्यस्मिन् विषये तत्र प्रतिपादनं कृतमस्ति। तर्हि एतयोः यथा साङ्ख्यदर्शने 25 तत्त्वानां निरूपणं कृतमस्ति, ततोऽधिकं पुरुषविशेषं स्वीकृत्य 26 तत्त्वानि सन्ति इति कथयन् अष्टाङ्गयोगद्वारा कथं मानसिकानन्दं प्राप्नुयामः वयमिति प्रतिपादनात् तत्त्वानां साम्यात् प्रमाणानां साम्याच्च एतयोः दर्शनयोः साम्यत्वम् आगतमिति साङ्ख्ययोगदर्शने एकयुगलम्। एवमेव पूर्वमीमांसा उत्तरमीमांसा च। पूर्वमीमांसा धर्ममीमांसा वर्तते। अत्र धर्मः इत्युक्ते यज्ञः, कर्म, यज्ञः वर्तते। यज्ञसम्पादनमेव तत्र साधनं कर्म वर्तते। किन्तु अत्र उत्तरमीमांसायां ज्ञानमेव कर्म, ज्ञानसम्पादनमेव। तस्मात् विषयाणां प्रतिपादनं तथा प्रतिपादनशैल्याः एक समानतन्त्रत्वात् अनयोः अपि समानतन्त्रत्वं सिद्ध्यति। तर्हि समानतन्त्रत्वम् आगतं, तस्मात् युगलत्रयं सिद्धम् अभवत्। एतेषां दर्शनानां के प्रवर्तकाः इति चिन्तयामः। न्यायदर्शनं प्रथमं। न्यायदर्शनस्य प्रवर्तकः वर्तते महर्षि गौतमः। अनेन न्यायसूत्रं रचितं। न्यायसूत्रे 5 अध्यायाः सन्ति। एकैकस्मिन् अध्याये आह्निकद्वयं वर्तते। आहत्य 50 सूत्राणि तत्र सन्ति। तथैव न्यायसूत्राणाम् उपरि भाष्यमपि लिखितं। तत्र भाष्यकारः वर्तते महर्षि वात्स्यायनः। तथा भाष्यस्योपरि वार्तिकमपि लिखितवान् भगवान् उद्योतकराचार्यः। तथा वैशेषिकदर्शनस्य सूत्रप्रवर्तकः वर्तते महर्षि कणादः। कणादविरचितसूत्राणां भाष्यं रचितवान् प्रशस्तपादः। प्रशस्तपादभाष्यमिति नाम्ना सुप्रसिद्धम्। प्रशस्तपादस्योपरि व्याख्या रचिता श्रीधराचार्येण। तथा
सांख्यसूत्रं रचितवान् महर्षि कपिलः। वस्तुतः इदं दर्शनं बहु पूर्वकालादेव वर्तते, किन्तु सूत्रैः व्यावहारिकरूपेण लिखितबद्धरूपेण आगतमस्ति। तत्र प्रवर्तकः वर्तते महर्षि कपिलः। तेषु कपिलरचितसूत्रेषु सूत्राणां भाष्यं लिखितवान् विज्ञानभिक्षुना। विज्ञानभिक्षुः तत्र भाष्यं लिखितवान्। तस्य उपरि कारिकाः ईश्वरकृष्णेन लिखिताः सन्ति। आधुनिककाले सुप्रसिद्धाः एताः कारिकाः सन्ति। तथा योगदर्शनस्य परिचयं पश्यामः तर्हि योगदर्शनस्य सूत्रकारः वर्तते महर्षि पतञ्जलिः। महर्षि पतञ्जलिना लिखित योगसूत्राणाम् उपरि भाष्यं लिखितवान् बादरायणः व्यासः। तेषु भाष्यस्य उपरि अपि वार्तिकं लिखितवान् विज्ञानभिक्षुः। तथा पूर्वमीमांसा दर्शनस्य सूत्रप्रवर्तकः वर्तते महर्षि जैमिनिः। महर्षि जैमिनिना रचित सूत्राणां भाष्यं लिखितवान् शबरस्वामी। शबरस्वामिना रचित भाष्यस्योपरि तत्र पूर्वमीमांसा दर्शने कल्पत्रयं वर्तते। त्रिभिः आचार्यैः वार्तिकानि लिखितानि सन्ति। तत्र प्रभाकरगुरुः तेनापि वार्तिकं रचितं, तथा मिश्रः पार्थसारथिमिश्रः तेनापि तत्र भाष्यं वार्तिकं लिखितम्, एवं कुमारिलभट्टेनापि वार्तिकं लिखितम्। एते त्रयः अपि वार्तिककाराः तत्र सुप्रसिद्धाः सन्ति। तथा अन्तिमं दर्शनं वर्तते उत्तरमीमांसा दर्शनं। वेदान्तदर्शनम् इत्यपि एतस्य नाम वर्तते। एतस्य दर्शनस्य सूत्रकारः सूत्रप्रवर्तकः वर्तते भगवान् बादरायणः व्यासः। एतेन रचित सूत्राणां भाष्यं रचितवान् महर्षि भगवान् जगद्गुरुः आदिशङ्कराचार्यः। तेन लिखितं भाष्यं शाङ्करभाष्यमिति नाम्ना प्रसिद्धं, तथा शारीरकभाष्यम् इति नाम्नापि प्रसिद्धम्। आधुनिककाले तेषां सर्वेषामपि अध्ययनम् अध्यापनं वर्तते एव।